प्रिय वीक्षकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थितः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य आचार्यः अथ केन्द्रीय योजनानां निदेशकः प्रोफेसर मधुकेश्वर भट्टवर्यः। महोदय, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतं व्याहरामि। भवतः अपि धन्यवादं विज्ञापयामि महोदय। आचार्यवर्य, सर्वादौ प्रष्टुम् इच्छामि यत् भवान् केन्द्रीय संस्कृत विश्वविद्यालये अनेकेषु पदेषु कार्यं कुर्वन् अस्ति। तत्रापि संस्कृत संवर्धन योजनानां भवान् निदेशकत्वमपि निभालयति। एतासां योजनानां वैशिष्ट्यं किमस्ति? महोदय, केन्द्रीय विश्वविद्यालयेन सञ्चाल्यमानाः इमाः योजनाः वस्तुतः भारतसर्वकारस्य शिक्षामन्त्रालयस्य मन्त्रालयेन सञ्चाल्यमानाः इमाः योजनाः सन्ति। केन्द्रीय संस्कृत विश्वविद्यालयः नोडल एजेन्सी रूपेण कार्यं करोति। प्रायः 13 संस्कृत संवर्धन योजनाः अत्र अन्तर्भवन्ति। तत्र प्रमुखाः वर्तन्ते संस्कृत अध्येतॄणां कृते छात्रवृत्तिप्रदानं प्रमुखम्। एवमेव संस्कृतविद्यालयेषु महाविद्यालयेषु ये कार्यं कुर्वन्ति अध्यापकाः तेषां कृतेपि अनुदानराशिः अनया योजनया अत्र दीयते। एवमेव शास्त्रचूडामणिः इति काचित् योजना वर्तते। ये विद्वांसः वर्तन्ते स्वगृहे अथवा महाविद्यालये ये कार्यं कुर्वन्ति, शास्त्रेषु परिश्रमं कुर्वन्ति ये विद्वांसः, तेषां कृते शास्त्रचूडामणिः इति काचित् योजना परिकल्पिता वर्तते। एवमेव 13 योजनाः अत्र वर्तन्ते। छात्रवृत्तिविषये मया अत्र उल्लेखः कृतः। प्रायः नवमकक्षातः विद्यावारिधिकक्षां यावत् अस्माभिः अत्र छात्रवृत्तिः प्रदीयते। इमे अंशाः अत्र मुख्याः सन्ति। केन्द्रीय योजनायां शास्त्राणां भारतीय ज्ञानपरम्परा सम्बद्धानां विषयाणाम् अध्ययनाय कीदृशी अत्र योजना अस्ति? कृपया विज्ञापयतु। अत्र अस्माभिः काचित् योजना परिकल्पिता वर्तते। 18 परियोजना इति वर्तते। भारतसर्वकारस्य शिक्षामन्त्रालयेन इयं सञ्चाल्यमाना योजना। अत्र 18 विभागाः वर्तन्ते। यथा योजनारूपेण अस्माभिः यथा ग्रन्थानां पुनः प्रकाशनम्, अपि च भारतीयज्ञानपरम्परायां विद्यमानानाम् अनेकेषां ग्रन्थानां पुनः प्रकाशनम् अपि भविष्यति। एवमेव सहस्रशः पाण्डुलिपयः वर्तन्ते, तेषामपि प्रकाशनार्थम् अत्र अस्माभिः अनुदानराशिः अनया योजनया परिदीयते। एवमेव 18 योजनाः अत्र वर्तन्ते। एवं संस्कृतस्य प्रचारार्थम् अत्र आवासीय प्रशिक्षणार्थमपि अस्माभिः धनराशिः अत्र प्रदीयते। एवं रूपेण 18 परियोजनामाध्यमेन संस्कृतस्य प्रचारः अपि च भारतीयज्ञानपरम्परायाः प्रचारश्च अनेन माध्यमेन अस्माभिः क्रियते। आचार्यवर्य, यदि आधुनिकविषयान् चर्चयामः चेत् केन्द्रीय संस्कृत विश्वविद्यालये के विषयाः सन्ति ये पाठ्यक्रमे योजिताः, एवं च येन संस्कृतेतरजनाः अपि अनेन सम्पृक्ताः भवेयुः? भारतीयं विधिशास्त्रम् अधिकृत्य छात्राः जानीयुः। अपि च न केवलं प्राचीनविधिशास्त्रम्, अपि च आधुनिकपद्धत्या प्राचीनविधिशास्त्रं ते पठेयुः, छात्राः अधिगच्छेयुः इति कारणेन अस्माकं माननीयकुलपतिभिः अयं नूतनः पाठ्यक्रमः अस्माभिः विश्वविद्यालयेन आरब्धः वर्तते। अधुना प्रवेशारम्भः जातः केन्द्रीयसंस्कृतविश्वविद्यालयस्य जयपुरपरिसरे। न केवलं तत्र अयं पाठ्यक्रमः, अपि च प्राशासनिकक्षेत्रेषु अपि संस्कृतज्ञाः संस्कृतछात्राः प्रविशेयुः इति धिया अस्माभिः इदानीं लखनौ परिसरे अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य लखनौ परिसरे एडमिनिस्ट्रेटिव् विषये UPSC परीक्षासु ये छात्राः भागं ग्रहीतुम् इच्छन्ति सज्जतायै तेषां कृते अयं पाठ्यक्रमः नूतनपाठ्यक्रमः अत्र अस्माभिः केन्द्रीयविश्वविद्यालयेन आरब्धः वर्तते। येन न केवलं अध्यापनक्षेत्रे संस्कृतछात्राः प्रविशेयुः, अपि च
प्राशासनिकक्षेत्रेपि संस्कृतछात्राः प्रविशेयुः, एवमेव विधिक्षेत्रेपि संस्कृतछात्राः प्रविशेयुः इति धिया इमे पाठ्यक्रमाः नूतनतया आरब्धाः वर्तन्ते। महोदय, प्रायः संस्कृतविश्वविद्यालयेषु संस्कृतभाषायामेव पाठ्यक्रमः निर्मितः वर्तते। तर्हि किं जनानां सुखबोधाय किं सरलमानकसंस्कृतस्य अत्र प्रयोगः कृतः वा? सत्यं कृतं विद्यते। इदानीम् अस्माकं विश्वविद्यालये एव आधुनिकविषयाः ये वर्तन्ते, अर्थशास्त्रम् अपि च सङ्गणकविज्ञानम्, एते विषयाः एवमेव भारतीयाः भाषाः वर्तन्ते। यथा इदानीं कश्चन उडिया भाषां यः जानाति कश्चन छात्रः, सः उडिया भाषया एव तत्पत्रं लेखितुं प्रभवति। एवमेव मलयाळभाषया अपि पत्रं लेखितुं प्रभवति। किन्तु संस्कृतशास्त्रार्थं ये निर्दिष्टानि यानि पत्राणि वर्तन्ते, तानि पत्राणि संस्कृतमाध्यमेन छात्राः लेखितुं शक्नुवन्ति। एवं भवता उक्तं सरलमानकसंस्कृतविषये अस्माकं विश्वविद्यालये सरलमानकसंस्कृतेनैव पठनपाठनकार्यञ्च प्रवर्तते। सरलमानकसंस्कृतम् इत्युक्ते स्तरानुगुणं, यतोहि वयं यथा समाजे भिन्नभिन्नाः जनाः भवन्ति, सर्वेषां जनानां स्तरः समानः भवितुं नार्हति। तद् स्तरानुगुणं यदि पाठ्यक्रमः भवति, इदमेव सरलमानकसंस्कृतं। भिन्नतया अत्र नास्ति। तत्तत् स्तरं दृष्ट्वा, बालस्य स्तरं दृष्ट्वा, यूनः स्तरं दृष्ट्वा, एवमेव विदुषः स्तरं दृष्ट्वा यः पाठ्यक्रमः अथवा पाठनं यद् भविष्यति तदेव सरलमानकसंस्कृतम्। इत्युक्ते संस्कृतमतिरिच्य अन्यभाषासु अपि तत्र पाठनं भवति? न, अवश्यं। यतोहि इदानीम् आधुनिक सङ्गणकविज्ञानं वर्तते। आधुनिकसङ्गणकविज्ञानं क्वचित् आङ्ग्लभाषया, क्वचित् हिन्दीभाषया अपि तस्य पाठनं भविष्यत्येव। एवमेव अर्थशास्त्रं विद्यते, आङ्ग्लभाषया अपि अर्थशास्त्रस्य पाठनम्, एवमेव हिन्दीभाषया अपि पाठनं भविष्यति। यतोहि भाषा अवगमने भाषा एकं साधनं वर्तते, तावदेव। अतः यथा संस्कृतभाषया वयम् अवगमनं करिष्यामः, एवं भारतीयभाषाभिः अपि वयम् अवगमनं करिष्यामः। अतः न केवलं संस्कृतेन सह अन्याः भाषा अपि अत्र सम्मिलिताः वर्तन्ते। यतोहि अन्याः भाषाः अपि अस्माभिः ज्ञातव्याः वर्तन्ते। यतोहि तासु भाषासु अपि ये वैज्ञानिक अंशाः, भारतीयज्ञानपरम्परायाः ये अंशाः वर्तन्ते, तेषामपि अभिज्ञा भवेत्, अपि च तेषामपि ज्ञानम् अपेक्षितमस्ति इति कारणेन इमाः भाषाः अस्माभिः पाठ्यन्ते। किं तत्र वैदेशिकाः छात्राः अपि संस्कृतं पठनाय आगच्छन्ति वा? न, अवश्यम्। इदानीं मम अधीनैव कश्चन रूस् देशीयः कश्चन छात्रः, आन्द्रे रुज़ोल्को इति, अत्र शोधकार्यं कुर्वन् वर्तते। व्याकरणस्य कारकविभक्तीनाम् एवमेव रूस् भाषायाः विभक्तीनां तौलनिकमध्ययनं करिष्यति। एवञ्च तत्र सः वदति, यथा संस्कृतभाषायाः विभक्तीनां यथा अत्र क्रमः वर्तते, तथैव तत्रापि अस्माभिः कश्चन नूतनः क्रमः अस्माभिः निर्मातव्यः इति क्रमः तेन निर्मितः संस्कृतमनुसृत्य, संस्कृतपाणिनीयं व्याकरणमनुसृत्य तेन रूस् भाषायाः कश्चन पाठ्यक्रमः, व्याकरणपाठ्यक्रमः तेन निर्मितः वर्तते तौलनिक अध्ययनेन। एवं तत्रापि एवमेव संस्कृतभाषायाः चर्चा यदा भविष्यति तदा ज्ञायते संस्कृतभाषया सह रूस् भाषायाः महान् सम्बन्धः वर्तते। क्वचित् विभक्तीनां विषये वा भवतु अथवा शब्दानां विषये वा भवतु। यतोहि संस्कृतभाषा अपि च रूस् भाषा एकस्मिन्नेव वृक्षस्य अधीने भवति इति कारणेन तयोः भाषयोः साम्यं वर्तते। अतः तेन अयं शोधविषयः स्वीकृतः वर्तते। एवम् अस्माकं केन्द्रीयविश्वविद्यालयस्य रघुनाथकीर्तिपरिसरः इति वर्तते देवप्रयागे, तत्रापि बहवः वैदेशिकछात्राः पठन्ति। अस्माकं बहुषु परिसरेषु वैदेशिकछात्राः पठनार्थम् आगच्छन्ति, अध्ययनं कुर्वन्ति। अपि च एवमेव केन्द्रीयसंस्कृतविश्वविद्यालयस्य मुक्तस्वाध्यायपीठे प्रायः 25 देशेभ्यः छात्राः अत्र अध्ययनार्थं क्वचित् आन्लैन् माध्यमेन आगच्छन्ति। एवमेव
प्रवेशं स्वीकुर्वन्ति, प्रवेशम् अत्र इदानीमपि अध्ययनं कुर्वन्तः वर्तन्ते। अतः सर्वेपि आकर्षिताः वर्तन्ते, यतोहि यत्र ज्ञानं यत्र वर्तते तत्र अवश्यं सर्वे आगच्छन्ति। अतः संस्कृतभाषा, यतोहि संस्कृतभाषायाः इदं वैशिष्ट्यं वर्तते, तत्र ज्ञानं निहितम्। अतः एव ज्ञानपरम्परा इति भारतसर्वकारस्य विशिष्टा परिकल्पना वर्तते, यतोहि ज्ञानं यत्र वर्तते तत्र सर्वेपि आकर्षिताः भवन्ति। आचार्यवर्य, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थम् अहं वार्तावलीपक्षतः दूरदर्शनपरिवारपक्षतः धन्यवादान् ज्ञापयामि। नमो नमः। भवतामपि समेषां दूरदर्शनस्य कृतेपि अहं धन्यवादं प्रकटयामि, भवते अपि अहं धन्यवादं प्रकटयामि।